एवं प्राप्ते उच्यते न आत्मिकत्वग्रहणं प्रतीकेषु केषु हि न परं ब्रह्म उपास्यं किन्तु ब्रह्मदृष्ट्या मनः प्रकृतिकम् उपास्यं तत्र मन आदि विशिष्टस्य ब्रह्मणः एव उपास्यत्वेऽपि मन आदेः ब्रह्म गुणत्वाभावात् विकारत्वयुत मन आदि विशिष्टे ब्रह्मणि न आत्मिकत्वग्रहणं किन्तु सत्यत्वादि विशिष्टे अक्षर ब्रह्मणि एव आत्मिकत्वग्रहणम् आत्मनोऽपि विकारास्पदत्वं स्यात् अतः प्रतीके मनः प्रकृत्यङ्गोपासने हि आत्मिकत्वग्रहणं न उपासकानां नहि तत्र नारायणः साक्षात् उपास्यः इति ब्रह्मदृष्टिः उत्कृष्टा प्रतीकोपासनेषु मन आदित्यादि प्रतीके ब्रह्मदृष्टिः उपासकेन कर्तव्या उत ब्रह्मणि तद्दृष्टिः इति संदेहे पूर्वपक्षः मन आदीनां दृष्टिं ब्रह्मणि कृत्वा ब्रह्म उपासनीयम् मन आदित्यादेः एव फलदातृत्वात् इत्येवं प्राप्ते उच्यते अधिकं तु भेदनिर्देशात् अक्षरात् परतः परः परात् परतरो ब्रह्म तत्परात् परतो हरिः इति यस्मादक्षरमतितो अक्षरादपि चोत्तमः इत्यादिषु उत्कर्षात् परब्रह्मणः उत्कृष्टत्वावगमात् ब्रह्मदृष्टिः परब्रह्मदृष्टिः चतुर्थाध्यायस्य प्रथमे पादे चतुर्थम् अधिकरणम् आदित्यादिमत्यधिकरणम् आदित्यादिमतयश्च अंग उपपत्तेः इति इदमपि अधिकरणम् एकसूत्रात्मकम् तदादौ पारायणं चतुर्थस्यास्य अधिकरणस्य पूर्वत्र ब्रह्मणा उत्कृष्टत्वात् आदित्यादिषु तद्दृष्टिः उपासने अभिहिता इह तु य ऐवासौ तपदितमुद्गीतमुपासीता इत्यादिषु कर्माङ्गोपासनेषु उद्गीतादिषु आदित्यादिदृष्टिः कार्या उत विपर्यासेनैव इति संशयः किन्तावत् प्राप्तम् उद्गीतादीनाम् आदित्यादीनाञ्च कर्माङ्गत्वब्रह्मरूपत्वाविशेषात् अनियमः इति पूर्वपक्षे किन्तावत् पूर्वपक्षे प्राप्ते सिद्धान्तं वदामः उपपत्तेः आदित्यादीनां कर्माराध्यत्वेन उत्कृष्टत्वोपपत्तेः कर्माङ्ग उद्गीतादौ आदित्यादिमतयः तद्दृष्टयः कार्याः अंगायुक्तस्य कर्मणः फलातिशयसम्भवात् यत्खलु स्वतो वीर्यवत् क्रियमाणं च तस्यैव विद्यया संस्कृतस्य वीर्यवत्तरत्वरूप फलातिशयः यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इति वाक्यात् अवगम्यते एवञ्च ब्रह्मात्मत्वादिसाम्ये अपि उद्गीतादिक्रियाचोदनात् उद्गीतादेः क्रियमाणत्वेन फलसाधनत्वात् उद्गीतादिविपरीतसिद्धस्वभावस्य आदित्यादेः तथा अपलसाधनत्वात् साधनत्वाभावात् आदित्यादिदृष्टिः उद्गीतादिषु अंगेषु इति निर्णयः। उत्कृष्टः अपकृष्टे उत्कृष्टदृष्टिः कार्या इति पूर्वतन अधिकरणे अभिहिता। अतः मनादिषु ब्रह्मदृष्टिः कार्या मनादीनाम् अपकृष्टत्वात् अपकृष्टेषु
उद्गीत उत्कृष्टदृष्टिः ब्रह्मदृष्टिः इति पूर्वं प्रोक्तम्। एवञ्च ब्रह्म तु उत्कृष्टं तद्भिन्नं निखिलमपि अपकृष्टम् इत्यर्थः। तर्हि इदानीम् उद्गीतविद्यायाम् उद्गीतविद्या तु कर्माङ्गविद्या। कर्माङ्गविद्या इति चेत् कर्मकाण्डे यत् अग्निहोत्रादिकं कर्म अभिधीयते तत् कर्मणः अङ्गत्वेन रूपेण प्रोक्ता विद्या सा उद्गीतविद्या। यद्यपि उद्गीतविद्या ब्रह्मविद्या परन्तु कर्माङ्गक ब्रह्मविद्या। अतः कर्माङ्गविद्या इत्येवं रूपेणैव उच्यते। अत एव उद्गीतविद्यायाः प्रस्तावः कर्मकाण्डे पूर्वभागे एव आयाति। कर्मणः अङ्गभूतम् अतः कर्मकाण्डे आयाति। अतः वेदान्तलोके एव एवं प्रसिद्धिः उद्गीतविद्या इति चेत् कर्माङ्गब्रह्मविद्या इति। उद्गीतं गीतं गानम् उत् ऊर्ध्वम् उच्चैः गानम्। ऊर्ध्वमुखेन उच्चैः गानं कर्तव्यम् ओङ्कारस्य प्रणवस्य। अतः सा उद्गीतविद्या इत्येवं रूपेण प्रसिद्धिं गता। कर्मकाण्डे अभिहितत्वात् कर्माङ्गविद्या इत्येवं रूपेणापि अभिधीयमाना भवति सा विद्या। इदानीं ब्रह्म तु उत्कृष्टम्। आदित्यादिमतयः इत्यत्र आदित्यविद्यायामपि अभिधीयमानः सः परमपुरुषः परं ब्रह्मैव। आदित्यविद्या एवञ्च उद्गीतविद्या उभयत्रापि उपास्यञ्च परं ब्रह्म अभिधीयमानं परं ब्रह्म। अतः उत्कृष्टा एव एषा। उभयोः उत्कृष्टत्वे किं कर्तव्यम्? उभयत्र उभयविधा दृष्टिः कर्तव्या इत्यर्थः भवति। अतः प्रस्तावमानयति ब्रह्मणः उत्कृष्टत्वात् आदित्यादिषु तद्दृष्टिः अभिहिता। ब्रह्म उत्कृष्टम् एवञ्च आदित्यादिषु उत्कृष्टदृष्टिः इति चेत् उद्गीतदृष्टिः तद्दृष्टिः उपासने। परन्तु इह इति चेत् छान्दोग्योपनिषदि य एव असौ तपति तमुद्गीतमुपासीता। य एव असौ तपति। य एव असौ इत्येवं रूपेण प्रत्यभिज्ञानं कृत्वा यः तत्र पूर्वं प्रोक्तः स एव, यः तत्र पूर्वम् आदित्यविद्यायां प्रोक्तः स एव असौ पुरतः दृश्यमानः आकाशे तप्यमानः तन्तप्यमानः तन्तपते
अतिशयेन तपति इत्यर्थः। सः कः इति चेत् स एव आदित्यादिविद्यायां प्रोक्तः खलु स एव। यः असौ अत्र आकाशे आदित्यमण्डले तपति य एवासौ तपति तं तत्तादृशम् एनं तं तप्यमानम् उद्गीतम् इति उपासीता। अभवत् खलु तर्हि तदानीं किमागतम्? उद्गीतादिषु आदित्यदृष्टिः। उद्गीतादिषु आदित्यदृष्टिः अपि कार्या। तेन किमभूत्? इदानीम् अत्र कः पक्षः ग्राह्यः? उद्गीते आदित्यदृष्टिः अथवा आदित्य उद्गीतदृष्टिः अथवा उभयम्? उभयमस्ति। उभयोः कृते अवकाशोऽस्ति, अतः उभयमेव वरम्। यतोहि उत्कृष्टे अपकृष्टदृष्टिः कर्तव्या इति पूर्वं प्रोक्तम्। इदानीम् अत्र उद्गीतादिषु आदित्यदृष्टिः इत्येवं रूपेण अभिहितम्। एवञ्च उभयमपि सम्भवति। आदित्यशब्देनापि अभिधीयमानः सः परमपुरुषः एव, उद्गीतशब्देनापि अभिधीयमानः सः परमपुरुषः एव। उभयोः उत्कृष्टत्वात् अत्र नियमः नास्ति इति खलु सिद्ध्यति। अतः एव असौ तपति तमुद्गीतमुपासीता इत्यादिषु उद्गीतादिषु आदित्यदृष्टिः इति न नियमः नास्ति। उत विपर्यासेनैव इति संशयः। किन्तावत् प्राप्तम्? उद्गीतादीनाम् आदित्यादीनां च कर्माङ्गकत्वात्, कर्माङ्गकत्व ब्रह्मस्वरूपत्व अविशेषात् आदित्यदृष्टिः इत्युच्यते। सः आदित्यः अपि कर्माङ्गे आयाति, उद्गीतमपि कर्माङ्गे आयाति। एवञ्च कर्माङ्गत्वेन रूपेण उभयं समानम्। अतः उभयत्व उभयविधा दृष्टिः। तत्र नियमो नास्ति। उद्गीते अपि आदित्यदृष्टिः भवितुमर्हति, आदित्ये अपि उद्गीतदृष्टिः भवितुमर्हति। कर्माङ्गत्वेन रूपेण उभयोः समानत्वात्। उभयमपि ब्रह्मस्वरूपमेव, परन्तु कर्माङ्गब्रह्मस्वरूपमेव। अतः कर्माङ्गब्रह्मस्वरूपत्व अविशेषात्, अभेदात्, भेदाभावात् ब्रह्मस्वरूपत्वेन रूपेण अनयोर्मध्ये भेदो नास्ति। कर्माङ्गब्रह्मस्वरूपत्वेन भेदो नास्ति। अतः अविशेषात् अनियमः इत्येवं रूपेण पूर्वपक्षे प्राप्ते वदामः। किमिति? उपपत्तेः आदित्यादीनां कर्माराध्यत्वेन उत्कृष्टत्वोपपत्तेः। तत्र आदित्यदृष्टिः उद्गीतापेक्षया उत्कृष्टं भवति। उद्गीतमपि कर्माङ्गम् आदित्यमपि कर्माङ्गम्। आदित्यः यो वर्तते सः आदित्यः कर्म अङ्गरूपेण आराध्यो भवति, सेव्यो भवति। उद्गीतं तु उद्गानं। गानेपि ब्रह्मबुद्धिः अस्ति, परन्तु आराध्यत्वं तु आदित्यस्य।
उभयोः साध्वोः समानयोः सत्त्वे यः यत्र आराध्यः सः मुख्यः भवति। सद्गुरुद्वयं द्वावपि स्तः स्वसंस्थाने स्वः आराध्यो भवति, तदानीं तत्र स्वः ज्येष्ठः भवति। कुतः? आराध्यत्वात्। एवमत्र उद्गीतामतिः अपि अस्ति, आदित्यमतिः अपि अस्ति, परन्तु आदित्यः कर्माङ्गब्रह्मविद्यायाम् आराध्यः भवति। अतः स्पष्टयन्ति आदित्यादीनां कर्माराध्यत्वेन उत्कृष्टत्व उपपत्तेः। कर्माराध्यत्वेन उत्कृष्टम् इदं तु केवलं कर्माङ्गम्, उभयं कर्माङ्गं, तत्र कर्माराध्यत्वेन उत्कृष्टता अस्ति आदित्ये। अतः कर्माङ्ग उद्गीतादौ आदित्यादिमतयः तद्दृष्टयः कार्याः। उद्गीतादौ एव आदित्यादिबुद्धिः, अपकृष्टे उत्कृष्टबुद्धिः। यद्यपि उद्गीतः नैव अपकृष्टः, परन्तु आदित्यः कर्माराध्यत्वेन रूपेण उत्कृष्टः, अतः उद्गीतः अपकृष्टः भवति। अतः स्पष्टयन्ति आदित्यादिमतयः तद्दृष्टयः कार्याः। कुत्र? उद्गीतादौ। तद्दृष्टि संस्कृत उद्गीताद्यङ्गयुक्तस्य कर्मणः। दीर्घम् एकम् अधिकम् आगतं तत्र अङ्गायुक्तस्य इति। तद्दृष्टि संस्कृत उद्गीताद्यङ्गयुक्तस्य। तद्दृष्टि संस्कारेण उद्गीतम् उत्कृष्टं भवति। तद्दृष्टि संस्कारेण इति चेत् आदित्यदृष्टि संस्कारेण। उद्गीते आदित्यदृष्टिकरणेन उद्गीते संस्कारः जागर्ति, तादृशसंस्कारयुक्तस्य इत्यर्थः। संस्कृतमुद्गीतं तत् संस्कृतोद्गीताङ्गयुक्तस्य कर्मणः फलातिशयसम्भवात्। तत्र संस्कारः जायते इति चेत् संस्कृत उद्गीतं तत् संस्कृत उद्गीतमिति चेत् उद्गीतम् उत्कृष्टं। पश्यन्तु, उद्गीतं केवलं प्रणवः ओङ्कारः उद्गानरूपेणैव भवति। यदा च आदित्यदृष्टिः उद्गीते भवति तदानीम् आदित्यदृष्टिः भवति, तदानीं सः उद्गीतः संस्कारमाप्नोति। तदनन्तरमेव तत्र संस्कृतोद्गीतं, तावत्पर्यन्तं संस्कृतोद्गीतं नास्ति। यद्यपि उद्गीतम् उत्कृष्टं, परन्तु आराध्यत्वेन रूपेण आदित्यः उत्कृष्टः। उत्कृष्टत्वात् सा दृष्टिः उद्गीते भवति, आदित्यदृष्टिः। आदित्यादिमतयः अङ्गे कर्माङ्गे उद्गीते कुतः उपपत्तेः? कथमुपपद्यते? उद्गीतमित्याकारकं यद्यपि गानम् उद्गानम् ओङ्कारः प्रणवः ब्रह्मवाच्यमेव तत्र सन्देहो नास्ति, परन्तु आदित्यस्य तत्र आराध्यत्वेन रूपेण उत्कृष्टत्वात् आदित्यादिमतयः अङ्गे उद्गीते। तदानीं तदुद्गीतम् अङ्गेन अङ्गदृष्टिः भूत् खलु। उद्गीत आदित्यादिदृष्ट्या संस्कृतः उद्गीतः, तत् संस्कृतोद्गीतं यद् वर्तते तत्
केवलं फलं न जनयति अपितु अतिशायितं फलं जनयति। अतः स्पष्टयन्ति फलातिशयसम्भवात् उद्गीतयुक्तं कर्म, उद्गीतं तु कर्माङ्गम्, अतः उद्गीतं कर्म, उद्गीतयुक्तं कर्म यद्वर्तते तत्कर्म आदित्यादिबुद्धिः अपि तत्र अस्ति इति कृत्वा फलातिशयं द्योतयति। आप करो, परंतु भगवान ने अंतर्यामी मानीने करजो तो फलातिशयं प्रापयति। लोके संप्रदायेपि एतादृश व्यवहारः वर्तते एव। તમને આ બધું કરવામાં અમે કોઈ વાંધો નથી, પણ ભગવાનને સંભાળીને કરજો। નામ અંતર્યામી રૂપેણ વિદ્યમાનમ તમ પરમપુરુષમ વિજ્ઞાય તદારાધ્ય બુદ્ધ્યા કરોતુ તદાनीं तद आराधनं फलातिशयं द्योतयति। एवं संस्कृतोद्गीतः तत् अङ्गयुक्तं भवति चेत् तदानीं तु कर्मांग उद्गीतं मिथ्याकारकं फलातिशयं संभावयति। तत्कथं वीर्यवत्तरं भवति। यदेव वीर्यवत्तरं यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्यपि च वाक्यम्। एतादृशं ज्ञात्वा एव कर्तव्यं। किं ज्ञात्वा कर्तव्यम्? आदित्यादि बुद्धियुक्त उत्कृष्ट उद्गीतस्य कर्मांगत्वेन रूपेण अनुसन्धानं कर्तव्यं। तेन जायमानं फलम् अत्यन्तम् उत्कृष्टं भवति। फलातिशयम् उत्पादयति, अतिशायितं फलं जनयति। तस्मिन् उद्गीते गुणातिशयस्य सत्वात्। गुणातिशयः कः? आदित्यादिमतयः। आदित्यादि बुद्धिः, बुद्धिः नाम विद्या ज्ञानं। ज्ञात्वा करोति, विद्यया करोति, तत् फलं जनयति, उत्कृष्टं फलं जनयति, पूर्णं फलं जनयति, दृढं फलं जनयति। अतः स्पष्टयति फलातिशयसम्भवात् यत् खलु स्वतो वीर्यवत् क्रियमाणञ्च तस्यैव विद्यया संस्कृतस्य। उद्गीतमेव वीर्यवत्, स्वतः उत्कृष्टं वीर्यवत्। वीर्यवत् इत्येतत् सामर्थ्यवत्। उद्गीतं तु सामर्थ्यवदेव खलु। तत्रैव विद्यया योजितम्। आदित्यादिमतयः अपि योजितः विद्यया युक्तं। यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति। यही लोक में भी बोलते हैं, जो करते हो वो जान से करो, जान के करो। पहले जानो पछी करजो। तो ज्ञात्वा यत् करोति तत् तु फलम् उत्कृष्टमेव भवति। फलम् एकदृष्ट्या तु दृढं भवति। फलम् एकदृष्ट्या तु पूर्णं भवति। अतिशायितं फलं जनयति। केवलं फलं न जनयति, बै प्रोडक्ट अपि यच्छति। आप जान के करते हो तो जान के ही सबको दिखाते हो, जान के ही सबको दिखाते हो। सभी उसमें ऐसे ही जोड़ते हैं। तो जब जोड़ते ही ज़्यादा तब अतिशायितं फलं भवत्येव। अतएव वाक्यमपि इति वाक्यात् अवगम्यते। एवञ्च ब्रह्मात्मत्वादि साम्येऽपि उद्गीतादि क्रियाचोदनात्। उद्गीतादि ब्रह्मात्मत्वं साम्यम्। उद्गीतविद्यायामपि ब्रह्मानुसन्धेयम्, आदित्यादि विद्यायामपि ब्रह्मानुसन्धेयम्। तथापि उद्गीतादि क्रियाचोदनात् उद्गीतमुपासीता, तमुद्गीतमुपासीता इति तत्र प्रेरणा वर्तते।
अतः उद्गीतादेः क्रियमाणत्वेन फलसाधनत्वात् उद्गीतादिविपरीतसिद्धस्वभावस्य आदित्यादेः तथा फलसाधनत्वाभावात् उद्गीतस्य फलातिशयित्वं वर्तते। केवलम् आदित्यबुद्धिः भवति चेत् तत्कृते तादृशं फलं नास्ति। उद्गीतोपासनमिति चेत् तत्तु अत्यन्तम् उत्कृष्टं। यद्यपि उत्कृष्टं तत् अपकृष्टे एव उत्कृष्टदृष्टिः कर्तव्या इति धिया तु आदित्य एव उद्गीतदृष्टिः कर्तव्या। परन्तु अत्र एतस्मिन् उद्गीते वीर्यवत्तरत्वेन रूपेण संस्कारं योजयति इति कृत्वा आदित्यादिबुद्धिः उद्गीते क्रियते। यद्यपि उभयं समानं तथापि कर्माङ्गत्वेन तु उभयं समानमेव खलु। अतः फलसाधनत्वात् उद्गीतादिविपरीतसिद्धस्वभावस्य आदित्यादेः तथा फलसाधनत्व अभावात्। यथा उद्गीतस्य फलसाधनत्वं वर्तते तथा फलसाधनत्वम् आदित्यस्य नास्ति। कर्माङ्गं मिथ्याकारकं यद्वर्तते तत् अतिशायितमेव फलं द्योतयति। अतः उत्कृष्टफलसाधनत्वस्य च विद्यमानत्वात् अत्र तथा नास्ति इति कृत्वा आदित्यादेः तथा फलसाधनत्वाभावात् आदित्यादिदृष्टिः उद्गीतादिषु। अतः उद्गीतादिष्वेव अत्र आदित्यादिदृष्टिः कार्या। पूर्व अधिकरणन्यायेन तु आदित्ये एव उद्गीतदृष्टिः कार्या भवति, यतः उद्गीतमुत्कृष्टं। परन्तु इदानीं यत् सिद्धं यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्यादि न्यायेन तदाधारेण तु अत्र उद्गीतादिदृष्टिः आदित्यादिदृष्टिः उद्गीतादिषु अङ्गेषु नाम कर्माङ्गेषु इत्येव निर्णयः भवति इत्यर्थः। इति आदित्यादिमत्यधिकरणम्। अग्रे आसीनाधिकरणम्। किञ्चित् दीर्घं सूत्रचतुष्टयात्मकं वर्तते। तत् अग्रिमे वर्गे एव श्वः एव आलोकयामः, तदानीं पूर्णं भवति। अथवा त्रिवादने भवत्कृते समयो अस्ति वा अद्य? अस्ति चेत् एकवारं दूरवाणीं कुर्वन्तु, तदानीं पूरयामः। नमो नमः। जय श्री स्वामी। मैं तो कुछ बाहर हो थोड़ा, इसलिए दोपहर 3 बजे टाइम पर पहुंच जाएंगे।